अस्य श्री महालक्ष्मी सहस्रनाम स्तोत्र महामन्त्रस्य सनत्कुमार ऋषिः, श्री महालक्ष्मी देवता, गायत्री छन्दः, श्रीं बीजम्, ह्रीं शक्तिः, क्लीं कीलकम्। मम अष्टैश्वर्य सिद्ध्यर्थे धर्मार्थ काम मोक्ष सिद्ध्यर्थं जप पारायणे विनियोगः। ॐ नाम्नां साष्टसहस्रं च ब्रूहि गार्ग्य महामते महालक्ष्म्याः महादेव्याः भुक्तिमुक्त्यर्थ सिद्धये। गार्ग्य उवाच। सनत्कुमारमासीनं द्वादशादित्य सन्निभम्।